केदारनाथः द्वितीयं वारं देशस्य बृहत्तमस्य प्रदेशस्य मुख्यमंत्री अद्य सायं लखनऊ नगरे आयोक्ष्यमाणस्य शपथग्रहण समारोहस्य भव्यसज्जाः प्रधानमन्त्रिणा नरेन्द्र मोदिना समं प्रदेशानां मुख्यमंत्रिणः मन्त्रिणश्च उपस्थिताः भविष्यन्ति। केन्द्रीय गृहमंत्री अमित शाहः अद्य लोकसभायां दिल्ली नगर निगम संशोधन विधेयकं प्रस्तोष्यति। सममेव केन्द्रीय वित्तमंत्री निर्मला सीतारमणः अद्य सदने वित्त विधेयकं प्रस्तोष्यति। राष्ट्रपतेः रामनाथ कोविंदस्य गुजरात यात्रायाः अद्य द्वितीयः दिवसः। राष्ट्रपति अद्य जामनगरे INS वल्सुरा इत्यस्मै प्रेसिडेंट कलर प्रदास्यति। नागरिक उड्डयन मंत्री ज्योतिरादित्य सिंधिया अद्य हैदराबादस्य बेगमपेट स्थले विंग्स इंडिया इति कार्यक्रमस्य पंचमं संस्करणं उद्घाटयिष्यति। एशियायाः बृहत्तमस्य नागरिक उड्डयन समारोहे प्रदर्शनी आयोजिता। अमेरिकी राष्ट्रपतिना कथितं यत् नाटो अधुना दृढ़ीभूतः। रूसदेशं G20 इतस्मात् बहिःकरणं चर्चनीयम्। ब्रिटिश प्रधानमन्त्रिणा भणितं यत् रूसविरुद्धे युद्धे युक्रेन देशः एकाकी नास्ति। संयुक्त राष्ट्र महासभायां यूक्रेन प्रस्तावे मतदान विषये भारतस्य दूरी। भारतेन कथितं यत् संयुक्त राष्ट्रेण शत्रुता समाप्तुं मानवीय साहाय्यार्थं प्रयासाः करणीयाः। अचिरमेव युद्धविरामं भवेत्। स्विस मुक्त बैडमिंटन स्पर्धायां सिंधु श्रीकांतयोः विजयम् अनवरतम्। अद्य तृतीयान्तिमस्य चक्रस्य स्पर्धा साइना नेहवालः स्पर्धायां पराजिता। अभिवादये, अहमस्मि सत्यप्रिया, अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज वार्ता प्रसारणे। अथ वार्ताः। उत्तर प्रदेशे योगी आदित्यनाथः द्वितीयं वारं मुख्यमंत्री रूपेण चितः। योगी आदित्यनाथः अद्य मुख्यमंत्रित्वेन शपथग्रहणं करिष्यति। लखनऊ नगरस्य लोकभवने आयोजिते उपवेशने भारतीय जनता विधायक दलस्य नेतृरूपेण चितः। उपवेशने वरिष्ठ भाजपा नेत्रा सुरेश खन्ना इत्यनेन योगी आदित्यनाथस्य नाम प्रस्तावं प्रस्तुतं। विधायक दलस्य सर्वे सदस्याः प्रस्तावस्यास्य समर्थनम् अकुर्वन्। योगी आदित्यनाथः भारतीय जनता दलस्य ईदृशः प्रथमः मुख्यमंत्री यः प्रदेशे स्वीयात् प्रथम कार्यकालानन्तरं द्वितीयं वारं मुख्यमंत्री भविष्यति। अस्मिन् अवसरे योगी आदित्यनाथेन प्रधानमन्त्रिणं नरेन्द्र मोदिनं प्रति, गृहमन्त्रिणं अमितशाहं तथा दलं प्रति आभार वचनानि प्रकटितानि। लोकसभायाद्य केन्द्रीय गृहमंत्री अमित शाहः दिल्ली नगर निगम संशोधन विधेयकं प्रस्तोष्यति। एतस्मात् प्राक् मंगलवासरे केन्द्रीय मंत्रिमंडलेन दिल्ल्यां सर्वान् नगर निगमान् सम्मेल्य एकीकरणाय विधेयक प्रस्तुतेः अनुज्ञा प्रदत्ता। केन्द्रीय वित्तमंत्री निर्मला सीतारमणः अद्य सदने विचारार्थं वित्त विधेयकं प्रस्तोष्यति। अनेन भावि वित्तवर्षस्य कृते केन्द्र प्रशासनस्य वित्तीय प्रस्तावाः आचरिष्यन्ते। एतदतिरिच्यं पञ्च विधेयकाः अपि आगामि चर्चायै सदने प्रस्तोष्यन्ते। राष्ट्रपतेः रामनाथ कोविंदस्य गुजरात यात्रायाम् अद्य द्वितीयः दिवसः। राष्ट्रपति अद्य INS वलसुरा इत्यस्मै प्रेसिडेंट कलर प्रदातुं जामनगरं प्राप्स्यति। प्रेसिडेंट कलर राष्ट्रस्य असाधारण सेवायाः सम्माने सैन्यदलेभ्यः प्रदीयमानेषु सम्मानेषु सर्वोच्चमस्ति। द्विचत्वारिंशदुत्तरैकोनविंशतितमे वर्षे स्थापितं INS वलसुरा भारतीय नौसेनायाः एकं प्रमुखं प्रशिक्षण प्रतिष्ठानमस्ति।
नागरिक उड्डयन मंत्री ज्योतिरादित्य सिंधिया अद्य हैदराबादस्य बेगमपेट स्थले विंग्स इंडिया इति कार्यक्रमस्य पंचमं संस्करणं औपचारिक रूपेण उद्घाटयिष्यति। गतदिवसे एशियायाः बृहत्तमस्य नागरिक उड्डयन समारोहे प्रदर्शनी आयोजिता। अधिकारिभिः आगामि विंशति वर्षेषु भारतस्य नागरिकोड्डयन क्षमताः योजनाश्च सूचिताः। भारतीय विमानोद्योगस्य सफलता अपि चर्चिता, यस्मिन् अस्य क्षेत्रस्य प्रकरणानि समस्याः तेषां समाधानानि चर्चितानि। चीन देशस्य विदेश मंत्री वांग ई गुरुवासरे आधिकारिक यात्रायै भारतं संप्राप्तः। अनुमीयते यत् वांग ई अद्य विदेश मंत्रिणा एस जयशंकरेण, राष्ट्रीय सुरक्षा परामर्शदा अजीत डोभालेन च साकं मेलिष्यति। अस्य मासस्य एकादश दिनांकेपि भारत चीनयोर्मध्ये लंबितानां विषयाणां समाधानं कर्तुं मंत्रणा सम्पादिता। उभयोर्देशयोर्मध्ये आततिं न्यूनीकर्तुं विदेश मंत्रिणा एस जयशंकरेण पूर्वमपि अनेकवारं वांग ई वर्येण साकं चर्चा कृतम्। राष्ट्रीय मानवाधिकारायोगेन पश्चिम बंगालस्य बीरभूम जनपदे जाताः हिंसक घटनाः स्वतः संज्ञानरूपे गृहीताः। आयोगेन ज्ञापनं प्रेषयित्वा पश्चिम बंगालस्य मुख्य सचिवः पुलिस महानिदेशकश्च आदिष्टाः यत्ते अस्मिन् प्रकरणे लिखित प्राथमिक्याः स्थितिः जनानां सुरक्षा सुनिश्चेतुम् उत्थापितानां चरणक्षेपानां विस्तृत सूचना चतुस्सप्ताहावधौ प्रददतु। देशे अधुना यावत् एकपञ्चाशल्लक्षाधिक द्व्यशीत्युत्तरैकशत कोटितोप्यधिकाः कोविड सूच्यौषधभ्यः प्रयुक्ताः सन्ति। ह्यस्तने दिवसे 26 लक्षाधिकाः कोविड सूच्यौषधयः प्रयुक्ताः। देशे द्वादशतः 14 वर्षीये आयुवर्गे 88 लक्षाधिकाः कोविड सूच्यौषधयः प्रयुक्ताः। स्वास्थ्य कार्यकर्तृभिः अग्रिम कार्यकर्तृभिः समं विशेषवर्गस्य लाभार्थिभ्यः 22 लक्षोत्तर द्विकोटितः अधिकाः अतिरिक्त सूच्यौषधयः प्रदत्ताः। गवर्नमेंट ई मार्केट प्लेस इति सर्वकारीयेण अंतर्जालीयेन आपणेन वर्तमान वित्तवर्षे 1,00,000 कोटि रूप्यकाणां क्रयमूल्यं प्राप्य ऐतिहासिकं कीर्तिमानं स्थापितम्। सर्वकारीय क्रय प्रक्रियायां पारदर्शितायै अंतर्जालीय क्रयणार्थं प्रशासनेन 16-2000 तमे वर्षे जेम पोर्टल इति प्रारब्धम्। प्रधानमंत्री नरेंद्र मोदी अस्मिन् उपलब्धौ हर्षं प्रकटितवान्। पीएम मोदी ट्वीट माध्यमेन अकथयत्, सर्वकारीयेण अन्तर्जालीयापणेन वर्तमान वित्तवर्षे 1,00,000 कोटि रूप्यकाणां क्रयमूल्यं प्राप्तम्। गतवर्षेषु एषा उल्लेखनीया वृद्धिरस्ति। जेम पोर्टल विशेषतया सूक्ष्म लघु मध्यमोद्यमान् सशक्तीकुरुते, यस्मिन् 57% क्रयमूल्यं सूक्ष्म लघु मध्यमोद्योगेभ्यः आयाति। जेम पोर्टल इत्यस्य उपलब्धिषु अस्य मुख्य कार्यकार्याधिकारी प्रशांत कुमार सिंहः एकां संचारवार्तां संबोधयत् किया। तेनोक्तं यत् अस्मिन् वित्तीये वर्षे 1,00,000 कोटि रूप्यकाणां व्यवसायः अभूत्। तत्रैव प्रारंभिकेषु वर्षेषु लक्ष्यप्राप्तौ 4 वर्षाणि व्यतीतानि। उत्तराखंड प्रदेशे मंत्रिमंडलस्य प्रथमे उपवेशने महत्वपूर्णः निर्णयः विहितः। प्रदेशे समान नागरिक संहितायै निर्णयः जातः। मुख्यमंत्रिणा कथितं यत् एका उच्चस्तरीया समितिः विधिपत्रं कृत्वा प्रस्तोष्यति, अनन्तरं प्रशासनं साधयिष्यति। युक्रेन देशे रूस देशस्य आक्रमण मध्ये अमेरिकी राष्ट्रपति अद्य पोलैंड देशं यास्यति। अमेरिकी राष्ट्रपति जो बाइडेन यूरोपीय देशैः सह चर्चानन्तरं रूस देशं न्यक्कर्तुं पदक्षेपाय उपायः करिष्यति। अमेरिकी राष्ट्रपतिना कथितं यत् नाटो अधुना दृढीभूतः। रूस देशं G20 इत्यस्मात् बहिः करणं चर्चनीयम्। ब्रिटिश प्रधानमंत्रिणा भणितं यत् रूस विरुद्धे युद्धे युक्रेन देशः एकाकी नास्ति। पाकिस्तान देशे इमरान खान प्रशासन विरुद्धं विपक्षिदलानां नेतृभिः अविश्वास प्रस्तावं चर्चयितुं अद्य उपवेशनम् आहूतम्।
विपक्षी नेतृभिः इमरान खानः अर्थव्यवस्थायाः विदेशनीतेश्च कुप्रबन्धनाय आक्षिप्तः। अविश्वासप्रस्तावः इमरान खानस्य कृते काठिन्यरूपे भविष्यति, यतो हि तस्य दलस्य सदस्यैः तस्य विरोधे मतदानाय निर्णयो विहितः। स्विस मुक्त बैडमिंटन स्पर्धायां सिंधु श्रीकांतयोः विजयम् अनवरतम्। अद्य तृतीयान्तिमस्य चक्रस्य स्पर्धा साइना नेहवालः स्पर्धायां पराजिता। स्पर्धायां साइना नेहवालः गुरुवासरे पराजिता। मलेशिया देशस्य किसोना सेल्वडुरे अस्यां स्पर्धायां विजितवती। तत्रैव पुरुषवर्गे किदांबी श्रीकांतः तृतीयान्तिमे चक्रे। तृतीयान्तिमस्य चक्रस्य स्पर्धा एंडर्स एंटोनस सेनेन सह स्पर्धिष्यते। पी कश्यपः स्विस मुक्त बैडमिंटन स्पर्धायाः पुरुष एकल वर्गस्य द्वितीयं चक्रं विजितवान्। कश्यपः अद्य एचएस प्रणायस्य विरुद्धं स्पर्धिष्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।